उत्तिष्ठोत्तिष्ठ श्रीलक्ष्मि विष्णुवक्षस्थलालये। उत्तिष्ठ करुणापूर्णे लोकानां शुभदायिनी। श्रीपद्ममध्यवसिते वरपद्मनेत्रे श्रीपद्महस्तचिरपूजित पद्मपादे श्रीपद्मजातजननी शुभपद्मवक्त्रे श्रीलक्ष्मि भक्तवरदे तव सुप्रभातम्। जाम्बूनदाभसमकान्ति विराजमाने तेजोस्वरूपिणि सुवर्ण विभूषणाङ्गी सौवर्ण वस्त्र परिवेष्टित दिव्यदेहे श्रीलक्ष्मि भक्तवरदे तव सुप्रभातम्। सर्वार्थसिद्धिप्रद विष्णु मनोनुकूले सम्प्रार्थिताखिल जनावन दिव्यशीले।